नमस्कारः, स्वागतम् अत्र भवतां सर्वेषाम् अस्मिन् संस्कृत वार्ता प्रसारणे। अहमस्मि सुनील जोशी। सम्प्रति अद्यतन वार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी देशत्रयस्य 5 दिवसीयां यात्रां सम्पाद्य नवदिल्लीं सम्प्राप्तः। स्वीय यात्रायाः अन्तिमे चरणे प्रधानमन्त्री श्रीलङ्का देशस्य यात्रां कृतवान्। 25 वर्षाणाम् अन्तरालान्तरं श्रीलङ्का यात्रार्थं गतः असौ प्रथमः प्रधानमन्त्री विद्यते। सांस्कृतिक दृष्ट्या महत्वपूर्णम् अनुराधापुर, थाई, मन्नार, जाफना चेति नगरत्रयस्य यात्रया सहैव प्रधानमन्त्रिणः श्री नरेन्द्र मोदिनः 2 दिवसीया ऐतिहासिकी श्रीलङ्का यात्रा सम्पन्ना। श्रीलङ्का यात्रायाः द्वितीये दिवसे प्रधानमन्त्री तमिल बाहुल्ययुतस्य जाफना द्वीपस्य यात्रां व्यदधात्। गृहयुद्धकाले विस्थापितेभ्यः भारतीय साहाय्येन निर्मितानां 27,000 गृहाणां श्रीमोदिना लोकार्पणं विहितम्। अवसरेऽस्मिन् सम्भाषमाणः प्रधानमन्त्री आशां प्राकटयत् यत् नूतन रेल परियोजनया क्षेत्रेऽस्मिन् विकासः सम्भविष्यति। इतः प्राक् प्रधानमन्त्रिणा अनुराधापुर नगर्यां श्रीलङ्का राष्ट्रपति मैत्रीपाल सिरिसेना महोदयेन साकं महाबोधि वृक्षस्य समर्चना विहिता। लंडन नगरस्य ऐतिहासिके पार्लियामेंट स्क्वायर स्थले गतदिने राष्ट्रपितुः महात्मा गान्धिनः प्रतिमायाः अनावरणं वित्तमन्त्रिणा अरुण जेटली महोदयेन विहितम्। अवसरेऽस्मिन् ब्रिटिश प्रधानमन्त्री डेविड कैमरूनः, अभिनेता अमिताभ बच्चनश्चापि उपस्थितौ आस्ताम्। महात्मा गान्धिनः दक्षिणाफ्रीका यात्रा सम्पादनस्य 100तमं वर्षं स्मर्तुम् अस्याः कांस्य प्रतिमायाः अनावरणं विहितमस्ति। महात्मा गान्धी तावत् प्रथमो भारतीयो विद्यते यस्मै सम्मानोऽयं प्रदत्तोऽस्ति। द एशियाटिक सोसाइटी ऑफ मुंबई इति संघटनेन शुक्रवासरे 21तमं न्यायमूर्ति केटी तैलंग स्मृति व्याख्यानं समायोजितम्। अवसरेऽस्मिन् मुंबई विश्वविद्यालयस्य संस्कृत विभागाध्यक्षा डॉ सिंधु डांगे महोदया एन्शियंट इंडियन संस्कृत नरेटिव्स द मीनिंग दे रिवील इति विषयम् अवलम्ब्य स्वीय व्याख्यानं प्रस्तुतवती। विषयेऽस्मिन् सम्भाषमाणया तया रामायण वेद सदृशेषु पौराणिक आध्यात्मिक साहित्यिक विषयेषु अपि विचाराः प्रस्तुताः। भारतीय संस्कृतेः पुरातन कथा सम्भारः तस्याः दर्पणः एव। अत्र जातीनां तथा वंशानां समन्वित सम्मिश्रणं दृश्यते। शापवृत्तान्ताः, वरदानप्रसङ्गाः अनेककूटान् मुखरीकुर्वन्ति। द्रव्ययज्ञात् प्रारभ्य ज्ञानयज्ञे परिणता यज्ञसङ्कल्पना, लोककल्याणाय मातृदेवतानाम् उत्पत्तिः इत्यादि विषयकं बहुविधं कथावाङ्मयं भारतीयसंस्कृतेः अनेकतायाम् एकता इति तत्त्वं विशदीकरोति। नवदिल्ल्यां साहित्य अकादेमी संस्थया 6 दिवसीय साहित्योत्सवः ह्यः सम्पन्नः। विगत वर्षस्य साहित्य अकादेमी पुरस्कारः कनकलोचनः इति संस्कृत कथा संग्रहस्य कृते आचार्य प्रभुनाथ द्विवेदी वर्याय अकादम्याः अध्यक्षेण प्रोफेसर विश्वनाथ प्रसाद तिवारी महोदयेन प्रदत्तः। अस्य पुरस्कारस्य अन्तर्गतं 1 लक्ष रूप्यकैः सह उत्कीर्ण ताम्रफलं प्रदीयते। साहित्योत्सवे अस्मिन् डॉक्टर श्री राजकुमार मिश्रेण श्रीमती सरोज कौशलेन च संस्कृत काव्यपाठं प्रस्तुतम्। किञ्च विगत वर्षस्य साहित्य अकादेमी अनुवाद पुरस्कारः श्री नारायण प्रकाश वर्याय प्रदानार्थम् उद्घोषितम्। आईसीसी विश्व चषक क्रिकेट स्पर्धायां गतदिने ऑकलैंड नगरे समायोजिते द्वन्द्वे भारतेन जिम्बाब्वे दलं षण्णां क्रीडकानां सुरक्षापूर्वकं पराजितम्। प्राग उपान्त्यचक्रीय स्पर्धायाम् अस्य मासस्य 19 दिनाङ्के भारतं बांग्लादेशेन सह संस्पर्धिष्यते। अनेन सहैव सम्पन्नतामाप्नोति संस्कृत वार्ता प्रसारणमेतत्। श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः। भवेत् तावत् शुभं मङ्गलम्।